श्रीः श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः जय जय देवी देवी चरणं देवी, चरणं श्री इन्द्राक्षीस्तोत्रं नारद उवाच इन्द्राक्षीस्तोत्रमाख्याहि नारायणगुणार्णव पार्वत्यै शिवम्प्रोक्तं परं कौदूहलं हि मे नारायण उवाच इन्द्राक्षीस्तोत्रमन्त्रस्य माहात्म्यं, केन ओज्यते इन्द्रेणादौ कृतं स्तोत्रं सर्वाबद्विनिवारणम् तदेवागं प्रवीण्यते प्रचदस्तवनारत अस्य श्री इन्द्राक्षीस्तोत्रमहामन्त्रस्य शशिपुरन्दरऋषिः अनुष्टुप्चन्दः इन्द्राक्षी दुर्गा देवता लक्ष्मीर्बीजं भुवनेश्वरी शक्तिः भवानि कीलकं मम प्रसाद सिद्धयतेजबे नियोगा का करण्यासका इन्द्र अक्षीयं गुष्ठाव्यां नमः महालक्ष्मी दर्ज्ञनीयं व्यां नमः महेश्वरी मद्यमाव्यां नमः अंबुजाक्षयि अनामिगां व्यां नमः गात्यायन्यै कनिष्ठिकाभ्यां नमः कौमार्यै करदलकरपृष्टाभ्यां नमः अङ्गन्यासः इन्द्राक्षै हृदयाय नमः महालक्ष्म्यै शिरसे स्वाहा महेश्वर्यै सिकायैव षट् अम्बुजाक्षै कवचाय गों गात्यायन्यै नेत्रयायैव षट् कुमार्यै अस्त्राय भट् ध्यानम् नेत्राणां दशबिसदै परिवृदामग्रशर्माम्बरां हे मा बाम्मगीं विलम्बित मामुक्तं केशान्वितां गण्डामण्डितवादपद्मयुगलां नागेन्द्रकुम्भस्तनीं इन्द्राक्षीं परिचिन्तयामि मनसा कल्बोक्तसिद्धिप्रदाम् इन्द्राक्षीं द्विपूजां देवीं पीदवस्त्र त्वयान्वितां वामहस्ते वज्रतराम् दक्षिणेन वरप्रदाम् इन्द्राक्षीं सखयुवतीं नानालङ्कारभूषितां प्रसन्नवदनां भोजाम सरोगणसेवितां द्विभुजां सौम्यवधानाम् पासाङ्गुजतरां परां त्रैलोक्यमोहिनीं देवीं इन्द्राक्षी नामकीर्तितां पीनाम्बरां वन्द्रधरेकहस्तां नानाविदालङ्करणां प्रसन्ना मप्सरसेवितपादमत्माम् इन्द्राक्षीं मन्दे शिवधर्मपत्नीं पञ्चपूजा लं प्रदिव्यात्मिकायै गन्धं समर्पयामि हम् आकाशात्मिकायै पुष्पै पूजयामि यं वाय्वात्मिकायै दूपमाक्राभमामि रं अज्ञात्मिकायै दीपं दर्शयामि वं अमृतात्मिकायै अमृतं मघानैभेद्यं निवेदयामि सं सर्वात्मिकायै सर्वोपचारभोजां समर्पयामि दिग्देवदारक्ष इन्द्रवाच इन्द्राक्षी पूर्वदपादुवात्मग्नेयां तदेश्वरी कुमारी दक्षिणे पादु नैरृत्यां पादु पार्वती वाराही भसिमे पादु वायव्येनारसिंह्यबी उदीत्यां कालरात्रि माम् ऐशान्यां सर्वशक्तयः वैरव्यत्वं सदा पादु बात्मदो वैष्णवी तथा एवं दशदिशो रक्षित् सर्वदा भुवनीश्वरी ॐ ह्रीं श्रीं नमः स्तोत्रम् इन्द्राक्षी नाम सा देवी देवदै समुदाहृता, कुरी सा देवी दुर्गानाम्निविश्रुता नित्यानन्दि निराघारी निष्कलायै नमोऽस्तु ते गात्यायनी मगादेवी, चन्द्रकण्डा महातपाः सामित्री सा च गायत्री ब्रह्माणि ब्रह्ममादिनी नारायणी भद्रगाली रुद्राणी कृष्णपिङ्गला अग्निद्वाला रौद्रमुगी कालरात्रि तपस्विनी मेघस्वना सहस्राक्षी विकटाङ्गी जडोदरी महोदरी मुक्तकेशी गोररूपा महाबला अजितामद्रदा अनन्ता लोकगन्त्री शिवप्रिया शिवदूतीकराळी च प्रत्यक्षपरमेश्वरी इन्द्राणी इन्द्ररूपा च इन्द्रशक्तिपरायणी सदा संमोगिनी देवी सुन्दरी भुवनेश्वरी एकाक्षरी पराब्राह्मी स्थूलसूक्ष्मप्रवर्तिनी रक्त्यागरी रक्त रक्षा तन्द